इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचिका निधिः झाः। आदौ मुख्य वार्ताः। महाराष्ट्रे केन्द्रीय गृहमन्त्री अमितशाहः अद्य मराठा साम्राज्यस्य संस्थापकस्य शिवाजी महाराजस्य जन्मजयन्त्यवसरे पुणे नगरे छत्रपति शिवाजी महाराजस्य जीवनमाश्रित्य शिवसृष्टि नामधेयस्य उद्यानस्य उद्घाटनम् अकरोत्। विदेशमंत्री एस जयशंकरः ऑस्ट्रेलिया देशे भारतीय समुदायम् अभिलक्ष्य प्रचलितानां उग्र घटनानां उपरि विचारः प्रतिपादितः। केन्द्रीय गृहमंत्री गिरिराज सिंहः प्रोक्तवान् यत् नरेन्द्र मोदी प्रशासने मनरेगा इति योजनान्तर्गतं वित्तीय आय व्ययः प्रतिवर्षं संवर्धयति। स्वास्थ्य मन्त्रालयेन उक्तं यत् 22,000+ वर्षे भारतेन प्रथमं वारं 15,000+ प्रत्यारोपणानि अधिगतानि। अपि च क्रीडावार्तासु, नवदिल्ल्यां विहिते द्वितीय क्रिकेट निकष स्पर्धायां भारतदलेन ऑस्ट्रेलिया दलं 6 पराजित्य श्रृंखला इयं स्वायत्तीकृता। इदानीं वार्ताः विस्तरेण। महाराष्ट्रे केन्द्रीय गृहमन्त्री अमितशाहः अद्य मराठा साम्राज्यस्य संस्थापकस्य शिवाजी महाराजस्य जन्मजयन्त्यवसरे पुणे नगरे छत्रपति शिवाजी महाराजस्य जीवनमाश्रित्य शिवसृष्टि नामधेयस्य उद्यानस्य उद्घाटनम् अकरोत्। अद्य पुणे नगरस्य अम्बेगांव नगरे शिवाजी महाराजस्य इतिहासस्य चित्रणं कृत्वा शिवसृष्टि उद्यानस्य प्रथमचरणस्य उद्घाटनं कुर्वन् श्रीशाहः अवोचत् यत् शिवाजी महाराजस्य विषये पुरन्दरे वर्यस्य अनुसन्धानम् अद्वितीयम् अस्ति, यतः सः महान् मराठा योद्धायाः वास्तविक इतिहास सम्बद्धानां तथ्यानां प्रमाणानां च संग्रहणार्थं स्वजीवनस्य प्रायः 50 दत्तवान्। श्रीशाहः अवोचत् यत् गुजरातनगरे श्रीपाण्डुरङ्गस्य जनता राजा इति नाटकस्य मञ्चनेन यः प्रभावः उत्पन्नः तस्य विषये सः स्वयमेव अवगतो अस्ति। लोकार्पणावसरे महाराष्ट्रस्य मुख्यमंत्री एकनाथ शिन्दे, उपमुख्यमंत्री देवेन्द्र फडणवीसः च उपस्थितौ आस्ताम्। विदेशमंत्री एस जयशंकरः ऑस्ट्रेलिया देशे भारतीय समुदायम् अभिलक्ष्य प्रचलितानां उग्र घटनानां उपरि विचारः प्रतिपादितः। ह्यः सिडनी नगरे ऑस्ट्रेलियायाः विदेशमंत्री पेन्नी वांगस्य मेलनस्य समये सः इत्थम् अवदत्। डॉ जयशंकरः एकस्मिन् ट्वीट संदेशे प्रोक्तवान् यत् सः वांग महोदयेन सह परस्पर हितस्य विस्तृत विषयेषु विचार विमर्शम् अकरोत्। केन्द्रीय गृहमन्त्री गिरिराज सिंहः प्रोक्तवान् यत् नरेन्द्र मोदी प्रशासने मनरेगा इति योजनान्तर्गतं वित्तीय आय व्ययः प्रतिवर्षं संवर्धयति। गिरिराज सिंहः अद्य नोएडा क्षेत्रे सरसमेलके वार्ताहरान् सम्बोधयन् मनरेगा इत्यस्य वित्तीय आय व्यये अल्पताम् आधृत्य राहुल गांधिनः कट्वालोचितः। सममेव प्रोक्तवान् यत् राहुल गांधी तथ्यानां निरीक्षणं कृत्वा एव कश्चिदपि आरोपाः प्रतिपादनीयाः। प्रियाः श्रोतारः, संस्कृतवार्तायाः संस्करणमिदं इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र अथ न्यूज ऑन एआईआर चलदूरभाषीयतन्त्रांशे अपि उपलब्धो भविष्यति। भारतेन एकस्मिन् वर्षे प्रथमं वारं 15,000+ प्रत्यारोपणानि अधिगतानि। स्वास्थ्य सचिवः राजेश भूषणः अद्य नोटो इति राष्ट्रिय अंग ऊतक प्रत्यारोपण संघटनस्य वैज्ञानिक संवादे एकां जनसभां संबोधयन् प्रोक्तवान् यत् प्रत्यारोपण संख्यासु 27 प्रतिमिता वार्षिकी वृद्धिः समायाता।
सममेव तेन उदीरितं यत् कोविड इति महामार्याः पश्चात् प्रत्यारोपण गतिविधिषु तीव्रगत्या पुनरुत्थानं संजातम्। लद्दाखनगरे नवनियुक्तः उपराज्यपालः सेवानिवृत्तः ब्रिगेडियर बीडी मिश्रा अद्य लेहनगरे राजनिवासे पदस्य शपथं गृहीतवान्। जम्मूकश्मीरस्य एवं लद्दाख उच्चन्यायालयस्य मुख्य न्यायाधीशः एन कोटीश्वर सिंहः श्रीमिश्रां शपथवचनं प्रत्यज्ञापयत्। अवसरेऽस्मिन् लेह एवं करगिल पर्वतीय परिषदः निर्वाचित नेतारः अपि उपस्थिताः आसन्। इतः प्राक् लेहे तस्य पारम्परिकरीत्या स्वागतं कृतमासीत्। लद्दाख आरक्षकैः ब्रिगेडियर मिश्रावर्यं राजनिवासे गार्ड ऑफ ऑनर इति उपाधिः प्रदत्तः। ब्रिगेडियर बीडी मिश्रा लद्दाखस्य द्वितीयः उपराज्यपालः वर्तते। सः श्री राधाकृष्ण माथुरस्य स्थानं स्वीकरोति। मेघालये विधानसभा निर्वाचनाय प्रचार अभियानं सततं प्रचलति, यत्र भाजपादलस्य वरिष्ठ नेता नितिन गडकरी, हिमंत विश्वा शर्मा, कांग्रेस नेता मुकुल वासनिकः, नेशनल पीपल्स पार्टी इति दलस्य नेता कॉनराड के संगमः, तृणमूल कांग्रेस इत्यस्य नेता अभिषेकः बैनर्जी अथ अन्येषां राजनीतिक दलानां वरिष्ठाः प्रचारकाः तत्र जनसभाः आयोजयन्ति। राज्ये तावत् फरवरी मासस्य सप्त दिनांके मतदानं भविष्यति। अपरत्र नागालैंड राज्ये फरवरी मासस्य सप्तविंशति दिनांके आयोक्ष्यमानाय विधानसभा निर्वाचनाय प्रचाराभियानं सततं प्रचलनस्ति। मुख्यः निर्वाचनाधिकारी वीशशांक शेखरः विश्वासं व्यक्तवान् यत् राज्ये सुचारुरूपेण स्वतन्त्रं निष्पक्षं च निर्वाचनं सम्पत्स्यते। तदर्थं निर्वाचन कार्यालयः विभिन्नः सम्बद्ध पक्षैः समं सम्पर्कं साधयति। मतदानावधौ तत्र वरिष्ठ नागरिकेभ्यः दिव्यांगजनेभ्यः च विशेष सुविधा व्यवस्था विहिता अस्ति। नेशनलिस्ट डेमोक्रेटिक प्रोग्रेसिव पार्टी इति दलेन गतदिने नागालैंड विधानसभा निर्वाचनाय स्वीय घोषणापत्रं प्रकाशितम्। दलस्य वरिष्ठः नेता अथ मुख्यमंत्री नेफियो रियो अथ दलस्याध्यक्षः चिंग वांग कोनियांग इत्येषः घोषणापत्रं प्रकाशितवन्तो। कृषि विज्ञान केन्द्र इति संस्थया लद्दाखे कारगिल प्राकृतिक कृषिमालक्ष्य गंगशान गोमा कारगिले एकदिवसीय जागरूकता कार्यक्रमः समायोजितः। अस्मिन् कार्यक्रमे वैज्ञानिकः नंजीर हुसैनः शस्यचक्रीय प्रबन्धनं जलसंरक्षण प्रविधिः जैविक कीट प्रबन्धनं च इत्यादीनां विषये परिचर्चा विहिता। तेनोदीरितं यत् प्राकृतिक कृषिः रसायनमुक्तः पद्धतिः वर्तते। अपि च उक्तं यत् प्राकृतिक कृषिः पारिस्थितिकी आधारित कृषि प्रणालित्वेन मन्यते, यतोहि प्रणाली इयं कार्यात्मिकी जैव विविधताया सह शस्यानां वृक्षाणां पशुधतानां च एकीकरोति। जीएसटी इति वस्तुसेवा कर परिषदा राज्यानां लम्बितस्य वस्तुसेवा करस्य पूर्णतया क्षतिपूर्तिं धनप्रदान पुरस्सं कर्तुं निर्णीतम्। नवदिल्ल्यां ह्यः वित्तमन्त्रिणः निर्मला सीतारमणस्य अध्यक्षतायां परिषदः उपवेशनम् आकारितम्। उपवेशनानन्तरं वित्तमन्त्री उक्तवती यत् द्वाविंशत्यधिकद्विसहस्रतमाब्दस्य जून मासस्य कृते द्वयशीत्यधिकनवशतोत्तर षोडशसहस्रकोटि रूप्यकाणां लम्बिता वस्तुसेवाकर क्षतिपूर्तिः विधास्यते। जी20 भारतीय अध्यक्षतायाः अन्तर्गतं वित्तमन्त्रिणां केन्द्रीय वित्तकोषस्य राज्यपालानां प्रथमं जी20 उपवेशनं फरवरी मासस्य चतुर्विंशति दिनांकतः पञ्चविंशति दिनांकपर्यन्तं बेंगलुरुनगरे कर्नाटके च आयोजयिष्यते। नवदिल्ल्यां विहिते द्वितीय क्रिकेट निकष स्पर्धायां भारतदलेन ऑस्ट्रेलिया दलं षड् क्रीडकैः पराजित्य श्रृंखला इयं स्वायत्तीकृता। अस्याः श्रृंखलायाः तृतीया स्पर्धा मार्च मासस्य प्रथमे दिवसे इन्दौर नगरे क्रीडिष्यते इति वार्ताः।